योगाधीनां पतये नमो नमो मंत्रिणे पाणिजाय वृक्षाणां पतये नमो नमो चैकोखात्रांगयते पतीनां पतये नमो नमो कृष्णाय तावते सुत्वानां पतये नमो नमो सहमानाय व्याधिनां पतये नमो नमो निखंडिने नमो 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 निखंडिने बुद्धिमते तस्कारां पतये नमो नमो जिघाकुशो विक्रंकानां पतये नमो नमो नमः उष्णीक्षणे गिरिजा यकुरञ्जानां पतये नमो नमो युगपद्यो धन्वानिष्यवो नमो नमः आसन्नेभ्यः प्रतिदधानेभ्यश्चवो नमो नमः ओम नमो नमो नमः आयुष्यो धन्वानिष्यवो नमो नमो प्रसन्नविष्यवो नमो नमो सवद्यो जागृतिष्यवो नमो नमः सयानेभ्यः आसीनेभ्यश्चवो नमो नमो नमस्यो धन्वानिष्यवो नमो नमः सभाभ्यः भवतो नमो तेभ्यो नमतिष्यवो नमो नमः आसन्नेभ्यः प्रतिदधानेभ्यश्चवो नमो नमः उग्नाहतगुंहतिभ्यश्चवो नमो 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 गणेभ्यो गणपतिभ्यश्चवो नमो नमो विराटेभ्यो कृष्णपतिभ्यश्चवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्चवो नमो नमः कर्मारेभ्यश्चवो नमो नमो निघातेभ्यः पुण्यश्चेभ्यश्चवो नमो नमः नमो नमः क्षत्रभ्यः तभ्यश्चवो नमो नमः महाभ्यो अर्भकेभ्यश्चवो नमो नमः क्षत्रभ्यः तभ्यश्चवो नमो नमो अर्भकेभ्यश्चवो देवानां कुलालेभ्यः कर्मालेभ्यश्चवो नमो नमः आयुष्यो सर्वश्चवो नमो नमो सवायभ्यो जिघांसभ्यो विश्वानां पतये नमो नमः भवाय च रुद्राय च नमः सर्वाय च वसुपतये च नमो निग्रहाय च भीमाय च नमो कंठाय च नमः कपटिने च मुक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिबिविष्टाय च नमो मीजुष्टमाय च कुमते च नमो ऋष्वाय च मनाय च नमो भ्राते च बलिकेयसे च नमो भृताय च प्रति च नमो प्रथमाय च नमः आसुकेणाय च सुरथाय च नमः शूराय च भवेदिने च नमो बिल्बिने च कवचिने च नमो परमिने च वरोधिने च नमः सुताय च सुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमः धृष्णवे च त्रमसाय च नमः निगंगिराय कुमते तस्कराणां पतये नमः उर्वचाय च खल्याय च नमः वन्याय च कक्षाय च नमः प्रभाय च प्रतिश्रुवाय च नमः वन्याय च कक्षाय च नमः श्रमाय च प्रतिश्रुवाय च नमः आसुके नाय च सुरथाय च नमः शूराय च भवेदिने च नमः सुताय च सुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दुष्टवे च ब्रह्मसाय च नमः निगंगिरादिवैकुमते तस्कराणां पतये नमो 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 दुष्टेभ्यो दुष्टपतिभ्यो नमो नमो निघास्यो कदं पतये नमो नमः सुधाय च सुधन्वने च नमः सुध्याय च पद्याय च नमः काट्याय च निप्याय च नमः कुल्याय च सर्ष्याय च नमो देव्याय च मेजन्ताय च नमः